कृष्णप्रसादेन समस्तशैल साम्राज्यमाप्नोति च वैरिणोऽपि शक्रस्य यः प्राप बलिं स साक्षात् गोवर्धनो मे दिशतामभीष्टम्। स्वपृष्ठहस्ताम्बुजसौकुमार्य सुखानुभूतेरतिभूमिवृत्तेः महेन्द्रवज्राहतिमपि न जानन् गोवर्धनो मे दिशतामभीष्टम्। यत्रैव कृष्णो वृषभानुपुत्र्या दानं गृहीतुं कलहं वितेने श्रुतेः स्पृहा यत्र महती यतः श्री गोवर्धनो मे दिशतामभीष्टम्। स्नात्वा सरस्वशुकसमीरहस्ति यत्रैव नीपादी परागधूलिः आलोलयन् खेलति चारुसश्री गोवर्धनो मे दिशतामभीष्टम्। कस्तूरिकाभिर्शयितं किमत्रे यूहं प्रभोः स्वस्य मुहुर्वितन्वन् नैसर्गिकस्वीयशिलासुगन्धैः गोवर्धनो मे दिशतामभीष्टम्। वंशप्रतिध्वन्यानुसारवर्त्म दिदृक्षवो यत्र हरिं हरिण्याः यान्त्यो लभन्ते न हि विस्मिताः स गोवर्धनो मे दिशतामभीष्टम्। यत्रैव गङ्गामनुनाविराधाम् आरोह्य मध्ये तु निमग्ननौकः कृष्णो हि राधानुगलो बभौ स गोवर्धनो मे दिशतामभीष्टम्। विना भवेत् किं हरिदासवर्या पदाश्रयं भक्तिरतश्रयामि यमेव सप्रेम निजेशयोः श्रीगोवर्धनो मे दिशतामभीष्टम्। एतत्पठेद्यो हरिदासवर्या महानुभावाष्टकमार्द्रचेताः श्रीराधिका माधवयोः पदाब्ज दास्यं सविन्देदचिरेण साक्षात्। इति महामहोपाध्याय श्रीविश्वनाथचक्रवर्तिविरचितं श्रीगोवर्धनाष्टकं सम्पूर्णम्। कृष्णप्रसादेन समस्तशैल साम्राज्यमाप्नोति च वैरिणोऽपि शक्रस्य यः प्राप बलिं स साक्षात् गोवर्धनो मे दिशतामभीष्टम्। स्वपृष्ठहस्ताम्बुजसौकुमार्य सुखानुभूतेरतिभूमिवृत्तेः महेन्द्रवज्राहतिमपि न जानन् गोवर्धनो मे दिशतामभीष्टम्। यत्रैव कृष्णो वृषभानुपुत्र्या दानं गृहीतुं कलहं वितेने श्रुतेः स्पृहा यत्र महती यतः श्री गोवर्धनो मे दिशतामभीष्टम्। स्नात्वा सरस्वशुकसमीरहस्ति यत्रैव नीपादी परागधूलिः आलोलयन् खेलति चारुसश्री गोवर्धनो मे दिशतामभीष्टम्। कस्तूरिकाभिर्शयितं किमत्रे यूहं प्रभोः स्वस्य मुहुर्वितन्वन् नैसर्गिकस्वीयशिलासुगन्धैः गोवर्धनो मे दिशतामभीष्टम्। वंशप्रतिध्वन्यानुसारवर्त्म दिदृक्षवो यत्र हरिं हरिण्याः यान्त्यो लभन्ते न हि विस्मिताः स गोवर्धनो मे दिशतामभीष्टम्। यत्रैव गङ्गामनुनाविराधाम् आरोह्य मध्ये तु निमग्ननौकः कृष्णो हि राधानुगलो बभौ स गोवर्धनो मे दिशतामभीष्टम्। विना भवेत् किं हरिदासवर्या पदाश्रयं भक्तिरतश्रयामि यमेव सप्रेम निजेशयोः श्रीगोवर्धनो मे दिशतामभीष्टम्। एतत्पठेद्यो हरिदासवर्या
महानुभावाष्टकमार्द्रचेताः श्रीराधिका माधवयोः पदाब्ज दास्यं सविन्देदचिरेण साक्षात् इति महामहोपाध्याय श्रीविश्वनाथचक्रवर्तिविरचितं श्रीगोवर्धनाष्टकं सम्पूर्णम्। कृष्णप्रसादेन समस्तशैल साम्राज्यमाप्नोति च वैरिणोऽपि शक्रस्य यः प्रापबलिं स साक्षात् गोवर्धनो मे दिशतामभीष्टम्। स्वपृष्ठहस्ताम्बुजसौकुमार्य सुखानुभूतेरतिभूमिवृत्तेः महेन्द्रवज्राहतिमपि न जानन् गोवर्धनो मे दिशतामभीष्टम्। यत्रैव कृष्णो वृषभानुपुत्र्या दानं गृहीतुं कलहं वितेने श्रुतेः स्पृहा यत्र महती यतः श्री गोवर्धनो मे दिशतामभीष्टम्। स्नात्वा सरस्वशुकसमीरहस्ति यत्रैव नीपादी परागधूलिः आलोलयन् खेलति चारुसश्री गोवर्धनो मे दिशतामभीष्टम्। कस्तूरिकाभिर्शयितं किमत्रे यूहं प्रभोः स्वस्य मुहुर्वितन्वन् नैसर्गिकस्वीयशिलासुगन्धैः गोवर्धनो मे दिशतामभीष्टम्। वंशप्रतिध्वन्यानुसारवर्त्म दिदृक्षवो यत्र हरिं हरिण्याः यान्त्यो लभन्ते न हि विस्मिताः स गोवर्धनो मे दिशतामभीष्टम्। यत्रैव गङ्गामनुनाविराधाम् आरोह्य मध्ये तु निमग्ननौकः कृष्णो हि राधानुगलो बभौ स गोवर्धनो मे दिशतामभीष्टम्। विना भवेत् किं हरिदासवर्या पदाश्रयं भक्तिरतश्रयामि यमेव स प्रेम निजेशयोः श्रीगोवर्धनो मे दिशतामभीष्टम्। एतत् पठेद्यो हरिदासवर्या महानुभावाष्टकमार्द्रचेताः श्रीराधिका माधवयोः पदाब्ज दास्यं सविन्देदचिरेण साक्षात् इति महामहोपाध्याय श्रीविश्वनाथचक्रवर्तिविरचितं श्रीगोवर्धनाष्टकं सम्पूर्णम्। कृष्णप्रसादेन समस्तशैल साम्राज्यमाप्नोति च वैरिणोऽपि शक्रस्य यः प्रापबलिं स साक्षात् गोवर्धनो मे दिशतामभीष्टम्। स्वपृष्ठहस्ताम्बुजसौकुमार्य सुखानुभूतेरतिभूमिवृत्तेः महेन्द्रवज्राहतिमपि न जानन् गोवर्धनो मे दिशतामभीष्टम्। यत्रैव कृष्णो वृषभानुपुत्र्या दानं गृहीतुं कलहं वितेने श्रुतेः स्पृहा यत्र महती यतः श्री गोवर्धनो मे दिशतामभीष्टम्। स्नात्वा सरस्वशुकसमीरहस्ति यत्रैव नीपादी परागधूलिः आलोलयन् खेलति चारुसश्री गोवर्धनो मे दिशतामभीष्टम्। कस्तूरिकाभिर्शयितं किमत्रे यूहं प्रभोः स्वस्य मुहुर्वितन्वन् नैसर्गिकस्वीयशिलासुगन्धैः गोवर्धनो मे दिशतामभीष्टम्। वंशप्रतिध्वन्यानुसारवर्त्म दिदृक्षवो यत्र हरिं हरिण्याः यान्त्यो लभन्ते न हि विस्मिताः स गोवर्धनो मे दिशतामभीष्टम्। यत्रैव गङ्गामनुनाविराधाम् आरोह्य मध्ये तु निमग्ननौकः कृष्णो हि राधानुगलो
बभौ स गोवर्धनो मे दिशतामभीष्टम्। विना भवेत् किं हरिदासवर्या पदाश्रयं भक्तिरतश्रयामि। यमेव स प्रेम निजेशयोः श्रीगोवर्धनो मे दिशतामभीष्टम्। एतत् पठेद्यो हरिदासवर्या महानुभावाष्टकमार्द्रचेताः श्रीराधिका माधवयोः पदाब्ज दास्यं स विन्देदचिरेण साक्षात्। इति महामहोपाध्याय श्रीविश्वनाथचक्रवर्तिविरचितं श्रीगोवर्धनाष्टकं सम्पूर्णम्। कृष्णप्रसादेन समस्तशैल साम्राज्यमाप्नोति च वैरिणोऽपि। शक्रस्य यः प्रापबलिं स साक्षात् गोवर्धनो मे दिशतामभीष्टम्। स्वपृष्ठहस्ताम्बुजसौकुमार्य सुखानुभूतेरतिभूमिवृत्तेः महेन्द्रवज्राहतिमपि न जानन् गोवर्धनो मे दिशतामभीष्टम्। यत्रैव कृष्णो वृषभानुपुत्र्या दानं गृहीतुं कलहं वितेने। श्रुतेः स्पृहा यत्र महती यतः श्री गोवर्धनो मे दिशतामभीष्टम्। स्नात्वा सरस्वशुकसमीरहस्ति यत्रैव नीपादी परागधूलिः आलोलयन् खेलति चारुसश्री गोवर्धनो मे दिशतामभीष्टम्। कस्तूरिकाभिर्शयितं किमत्रे यूहं प्रभोः स्वस्य मुहुर्वितन्वन्। नैसर्गिकस्वीयशिलासुगन्धैः गोवर्धनो मे दिशतामभीष्टम्। वंशप्रतिध्वन्यानुसारवर्त्म दिदृक्षवो यत्र हरिं हरिण्याः यान्त्यो लभन्ते न हि विस्मिताः स गोवर्धनो मे दिशतामभीष्टम्। यत्रैव गङ्गामनुनाविराधाम् आरोह्य मध्ये तु निमग्ननौकः कृष्णो हि राधानुगलो बभौ स गोवर्धनो मे दिशतामभीष्टम्। विना भवेत् किं हरिदासवर्या पदाश्रयं भक्तिरतश्रयामि। यमेव स प्रेम निजेशयोः श्रीगोवर्धनो मे दिशतामभीष्टम्। एतत् पठेद्यो हरिदासवर्या महानुभावाष्टकमार्द्रचेताः श्रीराधिका माधवयोः पदाब्ज दास्यं स विन्देदचिरेण साक्षात्। इति महामहोपाध्याय श्रीविश्वनाथचक्रवर्तिविरचितं श्रीगोवर्धनाष्टकं सम्पूर्णम्। कृष्णप्रसादेन समस्तशैल साम्राज्यमाप्नोति च वैरिणोऽपि। शक्रस्य यः प्रापबलिं स साक्षात् गोवर्धनो मे दिशतामभीष्टम्। स्वपृष्ठहस्ताम्बुजसौकुमार्य सुखानुभूतेरतिभूमिवृत्तेः महेन्द्रवज्राहतिमपि न जानन् गोवर्धनो मे दिशतामभीष्टम्। यत्रैव कृष्णो वृषभानुपुत्र्या दानं गृहीतुं कलहं वितेने। श्रुतेः स्पृहा यत्र महती यतः श्री गोवर्धनो मे दिशतामभीष्टम्। स्नात्वा सरस्वशुकसमीरहस्ति यत्रैव नीपादी परागधूलिः आलोलयन् खेलति चारुसश्री गोवर्धनो मे दिशतामभीष्टम्। कस्तूरिकाभिर्शयितं किमत्रे यूहं प्रभोः स्वस्य मुहुर्वितन्वन्। नैसर्गिकस्वीयशिलासुगन्धैः गोवर्धनो मे दिशतामभीष्टम्।
वंशप्रतिध्वन्यानुसारवर्त्म दिदृक्षवो यत्र हरिं हरिण्याः यान्त्यो लभन्ते न हि विस्मिताः स गोवर्धनो मे दिशतामभीष्टम्। यत्रैव गङ्गामनुनाविराधाम् आरोह्य मध्ये तु निमग्ननौकः कृष्णो हि राधानुगलो बभौ स गोवर्धनो मे दिशतामभीष्टम्। विना भवेत् किं हरिदासवर्या पदाश्रयं भक्तिरतश्रयामि यमेव स प्रेम निजेशयोः श्रीगोवर्धनो मे दिशतामभीष्टम्। एतत् पठेद्यो हरिदासवर्या महानुभावाष्टकमार्द्रचेताः श्रीराधिका माधवयोः पदाब्ज दास्यं स विन्देदचिरेण साक्षात्। इति महामहोपाध्याय श्रीविश्वनाथचक्रवर्तिविरचितं श्रीगोवर्धनाष्टकं सम्पूर्णम्। कृष्णप्रसादेन समस्तशैल साम्राज्यमाप्नोति च वैरिणोऽपि शक्रस्य यः प्रापबलिं स साक्षात् गोवर्धनो मे दिशतामभीष्टम्। स्वपृष्ठहस्ताम्बुजसौकुमार्य सुखानुभूतेरतिभूमिवृत्तेः महेन्द्रवज्राहतिमपि न जानन् गोवर्धनो मे दिशतामभीष्टम्। यत्रैव कृष्णो वृषभानुपुत्र्या दानं गृहीतुं कलहं वितेने श्रुतेः स्पृहा यत्र महती यतः श्री गोवर्धनो मे दिशतामभीष्टम्। स्नात्वा सरस्वशुकसमीरहस्ति यत्रैव नीपादी परागधूलिः आलोलयन् खेलति चारुसश्री गोवर्धनो मे दिशतामभीष्टम्। कस्तूरिकाभिर्शयितं किमत्रे यूहं प्रभोः स्वस्य मुहुर्वितन्वन् नैसर्गिकस्वीयशिलासुगन्धैः गोवर्धनो मे दिशतामभीष्टम्। वंशप्रतिध्वन्यानुसारवर्त्म दिदृक्षवो यत्र हरिं हरिण्याः यान्त्यो लभन्ते न हि विस्मिताः स गोवर्धनो मे दिशतामभीष्टम्। यत्रैव गङ्गामनुनाविराधाम् आरोह्य मध्ये तु निमग्ननौकः कृष्णो हि राधानुगलो बभौ स गोवर्धनो मे दिशतामभीष्टम्। विना भवेत् किं हरिदासवर्या पदाश्रयं भक्तिरतश्रयामि यमेव स प्रेम निजेशयोः श्रीगोवर्धनो मे दिशतामभीष्टम्। एतत् पठेद्यो हरिदासवर्या महानुभावाष्टकमार्द्रचेताः श्रीराधिका माधवयोः पदाब्ज दास्यं स विन्देदचिरेण साक्षात्। इति महामहोपाध्याय श्रीविश्वनाथचक्रवर्तिविरचितं श्रीगोवर्धनाष्टकं सम्पूर्णम्।